मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्भगवद्गीता भाष्ये अष्टमः अध्यायः तत्र भाष्यस्य पीठिका आरम्भः अनन्तरं श्लोकानुगुणं आचार्याणां भाष्यसरणि सप्तमे परस्य ब्रह्मणो वासुदेवस्य उपास्यस्य निखिलचेतना चेतनवस्तुशेषित्वं कारणत्वं आधारत्वं सर्वशरीरतया सर्वप्रकारत्वेन सर्वशब्दवाच्यत्वं सर्वनियन्तृत्वं सर्वैश्च कल्याणगुणगणैरेकाश्रयत्वं तस्य च परतत्वं च तस्य च परतरत्वं च सत्त्वरजस्तमोमयैः देहेन्द्रियत्वेन भोग्यत्वेन चावस्थितैरुद्भावैः अनादिकालप्रवृत्तदुष्कृतप्रवाहहेतुकैः तस्य तिरोधानम् अत्युत्कृष्टसुकृतहेतुकभगवत्प्रपत्या च तन्निवर्तनम् सुकृततारतम्येन च प्रपत्तिवैशेष्यात् ऐश्वर्याक्षरयाथात्म्यभगवत्प्राप्त्यपेक्षया उपासकभेदं भगवन्तं प्रेप्सोः नित्ययुक्ततया एकभक्तितया च अत्यर्थपरमपुरुषप्रियत्वेन च शैष्ठ्यं दुर्लभत्वं च प्रतिपाद्य एषां त्रयाणां ज्ञातव्योपदे उपादेयज्ञातव्योपादेयभेदांश्च प्रास्तौषीत्। इदानीम् अष्टमे प्रस्तुतान् ज्ञातव्योपद उपादेयभेदान् विविनक्ति। आदौ सप्तमे अध्याये निरूपितान् अर्थान् संग्रह्य संग्रहेण उपपाद्य अष्टमे प्रतिपादयिष्यमाणः योऽयं विषयः तत् प्रदर्शयति। इदानीम् अष्टमे प्रस्तुतान् ज्ञातव्य उपादेयभेदान् विविनक्ति। पूर्वम् अत्यर्थपरमपुरुषप्रियत्वं तस्य नित्ययुक्तस्य एकभक्तिकस्य ज्ञानीभक्तस्य उपपादितम्, तस्य श्रैष्ठ्यमपि प्रतिपादितम्। तादृशः अयम् एकभक्तिः ज्ञानीभक्तः परमपुरुषमेव प्रेप्सुः भक्तः अत्यन्तं दुर्लभः इति तदीयं दुर्लभत्वं च प्रतिपादितम्। तेन सह ये च परमन्ये आर्तो जिज्ञासुरर्थार्थी इत्येवं रूपेण वर्तन्ते तेषाम् अपि त्रयाणां ज्ञातव्य उपादेय भेदाः प्रस्तुताः। तेषां त्रयाणां
ज्ञातव्य उपादेय भेदाः प्रस्तुताः। साधिभूतं, साधिदैवं, साधियज्ञं च ये परम अन्ये भक्ताः माम प्रयाणकाले विदुः तेपि ते प्रयाणकाले विदुः हन्तकाले इत्यर्थः। यतो हि ते अन्ये त्रयः भक्ताः अर्थार्थिनः नूतन ऐश्वर्यकामिनः एवमेव जिज्ञासवः, तथापि तादृश ऐश्वर्यप्राप्त्यर्थं तादृश ज्ञानप्राप्त्यर्थं परमपुरुषस्यैव वर्णं कुर्वन्ति। अतः परमपुरुषवर्णत्वं चतुर्षु अपि समानम्। अन्तिमस्तु न किमपि स्वस्मै कामयते, सर्वं परमपुरुषायैव, परमपुरुषमपि परमपुरुषस्य मुखोल्लासार्थमेव कामयते। तदीयम् आराधनम् उपासनादिकमपि परमपुरुषमुखोल्लासार्थं परमपुरुषप्रीत्यर्थम् अन्ततो गत्वा परमपुरुषसेवारूपं करोति। अतः सः ज्ञानी भक्तः, श्रेष्ठः, तादृशः भक्तः सर्वथा दुर्लभः इत्यपि उपपादितः आसीत्। इदानीम् अस्मिन् अध्याये अपि ये परं त्रयः आर्तः जिज्ञासुः अर्थार्थी इत्येवं रूपेण प्रसिद्धाः, तेषां च ये ज्ञातव्य उपादेयभेदाः प्रोक्ताः, साधिभूतं, साधियज्ञं, साधिदैवम् इत्येवं रूपेण विद्यमानाः इति, तेषामेव ज्ञातव्यान् उपादेयांश्च अंशान् भिन्नभिन्नरूपेण क्रमशः अत्र अग्रिमे अष्टमे अध्याये विविनक्ति विशेषेण विवरणं करोति। नाम परामृश्य सम्यक् विश्लेषणपुरस्सरम् उपपादयति इत्यर्थः। अतः सप्तमे किं प्रतिपादितम् इति सप्तमे आरभ्य प्रास्तौषीत् इत्येतावत्पर्यन्तेषु भागेषु सर्वप्रथमं किं कृतम्? परंब्रह्म पूर्णपुरुषोत्तमः अयं वासुदेवः एव उपास्यः इत्युक्तम्। वासुदेवः एव अयं श्रीकृष्णनारायणः परंब्रह्म उपास्यः। सप्तमे परस्य वासुदेवस्य ब्रह्मणो उपास्यस्य तस्य उपासन अनु अनुगुण गुणाः प्रतिपादिताः। केते गुणाः? शेषित्वं गुणः, कारणत्वं गुणः, आधारत्वं गुणः, अयं परमात्मा शेषी। कस्य शेषी? समस्तस्य प्रपंचस्य निखिल चेतनाचेतनात्मकस्य अस्य वस्तुजातस्य परिसमूहस्यैव सम्पूर्णस्य स्वां विहाय सर्वस्यापि शेषी इत्यर्थः।
स्वस्य अपरः शेषी नास्ति, स्वयमेव शेषी। अतः सर्वशेषित्वं परमपुरुषस्य, सर्वशेषित्वादेव हेतोः अयं सर्वकारणः, समस्तस्य प्रपंचस्य कारणभूतः इत्यर्थः। सकारणं करणाधिपाधिपः इत्यादि श्रुतिवाक्यादिकमपि उद्धृतमासीत्। अयमेव श्रीकृष्णनारायणः वासुदेवः समस्तस्य प्रपंचस्य आधारः, स्वयमेव प्रपंचरूपेण भवति, प्रकृतिरूपेण स्वयम् अभवत्, जीवभूतः अपि स्वयमेव, भूमिरापो अनलो वायुः खं मनो बुद्धिरेव च इत्यादिना मदीया प्रकृतिः अष्टधा विभक्ता अपरय अपरः अपराम् अन्यां प्रकृतिं जीवभूतां विदुः इति च परिपूर्णः प्रपञ्चः मत्प्रकारः, परिपूर्णः प्रपञ्चः मत्कृते प्रकाररूपेण विद्यमानः, अहं प्रपञ्चप्रकारः, तस्य परमपुरुषस्य सर्वप्रकारत्वं, चेतनाचेतनवस्तुजातप्रकारत्वं, वस्तुजातप्रकारः स एव, स एव बहु भवति, स एव पृथिव्यादिरूपेण वर्तते, स एव जीवरूपेण वर्तते। अतः सर्वेषामपि उपपादकानां शब्दानां पदानां परतः अपि वाच्यः अयमेव, घटादिषु अन्तर्यामिरूपेण घटादिस्वरूपेणापि स्वयमेव वर्तते। अतः घटः तस्य प्रकारः, स्वयं प्रकारी, अतः घटशब्देन वाच्यः घटस्य प्रकारीयो वर्तते, सः परमात्मा अन्तर्यामी एव। अतः सर्वशब्दवाच्यत्वमपि तस्यैव परमपुरुषस्य, सर्वनियन्तृत्वम् अन्तर्यामिरूपेण नियन्तृत्वमपि तस्य इति, तन्नियन्तृत्वं सर्वैश्च कल्याणगुणगणैः तस्यैव परमपुरुषस्य, ज्ञायते, तस्यैव परमपुरुषस्य आश्रयत्वम् एकाश्रयत्वम्। अतः यो यो यां यां तनुं भक्तः इत्यादिरीत्या यः यस्य कस्यापि अर्चनाम् उपासनां कर्तुमर्हति चेदपि तत्र अहं तादृशीं श्रद्धां तत्कृते तदीयकर्मानुगुणाम् अहमेव योजयामि इति च अकथयत्। अतः एकाश्रयत्वं सर्वैश्च कल्याणगुणैः अयम् एकः एव परमपुरुषः आश्रयरूपेण विद्यमानः, गुणाश्रयत्वं तस्मिन्नेकस्मिन्नेव, अत एव अयं सर्वस्मात् परः। परतत्त्वमिति चेत् इदमेव परं ब्रह्म वासुदेवनारायणस्वरूपं, स्वरूपः अयमेव इति च तस्मिन्नेव परतत्त्वञ्च परतत्त्वञ्च परतरत्वञ्च प्रतिपादितम्। सत्त्वरजस्तमोमयैः देहेन्द्रियत्वेन भोग्यत्वेन च अवस्थितैः भावैः अनादिकालप्रवृत्तदुष्कृतप्रवाहहेतुकैः तस्य तिरोधानम्। अयं परमात्मा सर्वत्रापि वर्तते, परन्तु एते अव्यक्तम्, एते किं चिन्तयन्ति? मां परमपुरुषं न चिन्तयन्ति, मां स्वसदृशं केवलं मनुष्यरूपेण आगतं रामकृष्णादिरूपेण इत्येवं रूपेण एते जानन्ति, परं भावम् अजानन्तः भवन्ति इत्यर्थः। किञ्च
सत्वरजस्तमोमयैहि देहेन्द्रियैहि, देहेन्द्रियैहि सर्वैहि अपि, देहेन्द्रियत्वेन भोग्यत्वेन च अवस्थितैहि भावैहि सर्वैहि अपि भावैहि येते माम न जानन्ति, उतः योगमायया अहम् समावृतः अस्मि अनादिकाल प्रवृत्त हेतुकैः, येते तेषां कृते तेषां कर्मानुगुणम् अहम् तिरोहितः भवामि इत्यर्थः। अत्युत्कृष्ट सुकृत हेतु भगवत् प्रपत्या, यदा च एते परम प्रकृष्टञ्च प्रपत्तिं कुर्वन्ति भक्तिं कुर्वन्ति मयि समर्पिताः भवन्ति तदानीमेव एतेषां कृते अहं प्राप्यो भवामि, तदपि तेषां पूर्वकृत सुकृत तारतम्येनैव प्राप्यते, तदपि उक्तम् अतः येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्व विनिर्मुक्ताः मां दृढव्रताः भजन्ते सर्वेपि मम भजनमपि कर्तुं नार्हन्ति मदाश्रयणमपि कर्तुं नार्हन्ति, येषां कृते अत्युत्कृष्ट सुकृतहेतुक भगवत्प्रपत्तिः वर्तते। पूर्व पूर्व अनेक जन्म कृत सुकृत बलेन ते मम शरणं गच्छति भगवत् प्रपदनार्थं अर्हाः भवन्ति तादृशानां कृते एव एतत् निवर्तितं भवति, अतः तत्प्रपत्या एव अत्युत्कृष्ट भगवत् प्रपत्या एव परमपुरुषस्य प्राप्तिः इत्यर्थः। सुकृततारतम्येन च प्रपत्तिवैशेष्यात्, प्रपत्तौ अपि तेषां सुकृततरतमभावः यो वर्तते तदानुगुण्येन भवति इत्यर्थः। अतः प्रपत्तौ अपि भेदः सुकृततारतम्येन भवति। ऐश्वर्याक्षरयाथात्म्यभगवत्प्राप्त्यपेक्षया अतः कश्चन आर्तः भवति मम प्रपतनं करोति परन्तु ऐश्वर्यार्थम्, अपरः कश्चित् मम प्रपतनं करोति अर्थार्थम्, अन्यः कश्चित् ज्ञानजिज्ञासया करोति परन्तु ज्ञानीभक्तः मत्प्रपतनं मदर्थमेव करोति इत्यतः तस्य वैशिष्ट्यमपि ऐश्वर्य अक्षरयाथात्म्यभगवत्प्रपत्यपेक्षया उपासकभेदं भगवन्तं प्रेप्सोः नित्ययुक्ततया एकभक्तितया च भगवन्तं यः प्राप्तुं कामयते इच्छति सः तादृशः ज्ञानीभक्तः मयि पूर्णरूपेण सार्वकालिकरूपेण विद्यमानः नित्यं मयि वर्तते, नाम 24/7 चतुर्विंशतिहोरापर्यन्तमपि ममैव प्रपदनं करोति, तदपि सततं करोति, नित्यं मयि एव युक्तः। कथं नवविधभक्त्या कीर्तनं केलिः इत्यादिरूपेण विशिष्टरूपेण मय्येव रतः भवति, मय्येव भक्तिः अन्यत्र कुत्रापि सतत अनुसन्धानरूपं ध्यानमपि तत्कृते न भवति, अतः सः मत्कृते अत्यर्थप्रियः, अत्यन्तं मत्कृते तु प्रियः इति चेत् अहं तं परित्यज्य न भवितुमर्हामि, सोपि मां परित्यज्य न भवितुमर्हति, अतः मद्विश्लेषमसहमानः अयं ज्ञानी भक्तः, अतः सः मत्कृते अत्यर्थं प्रियः, अत्यर्थं परमपुरुषप्रियत्वञ्च
तच्छ्रैष्ठ्यञ्जम् न केवलं तावदेव एतादृशः ज्ञानी भक्तः दुर्लभः इति च प्रास्तौषीत् त्रयाणां ज्ञातव्य उपादेय भेदांश्च प्रास्तौषीत् तेषां त्रयाणां उपादेय भेदांश्च किमिति साधिभूतं साधिदैवं साधियज्ञम् इत्यादिरूपेण भेदांश्च प्रास्तौषीत् प्रस्तावमकरोत् उपपादनमकरोत् कुत्र सप्तमे अध्याये इदानीम् अष्टमे प्रस्तुतान् ज्ञातव्य उपादेय भेदान् प्रस्तुतानेव ज्ञातव्य उपादेयान् तत्र भेदानपि आर्तः जिज्ञासुः अर्थार्थी इत्येतेष्वपि प्राप्तव्यं किं ज्ञातव्यं किम् उपादेयः कः उपादेये ग्रहणे च एतेषां भेदः कथं भवति इत्यादिकमपि अत्र अग्रे अष्टमे अध्याये आरम्भादेव उपपादयिष्यति विविनक्ति विश्लेषणपुरस्सरम् उपपादयति इत्यर्थः अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मम् कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोऽत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः अर्जुनः अत्र भगवन्तं पृच्छति आर्तः जिज्ञासुः अर्थार्थी इत्येवं रूपेण उपपाद्य साधियज्ञः साधिदैवः एवं साधिभूतम् इति च उपपाद्य साधियज्ञः साधिभूतं साधिदैवं साधियज्ञम् इत्येवं रूपेण च एतेषु विद्यमानं भेदमपि उपपाद्य ते एते त्रयः अपि मां विदुः यतोहि एते त्रयः अपि युक्तचेतसः योगः यस्मिन् वर्तते सः युक्तः योगः एतेषामपि परमपुरुषे अस्ति योगः सम्बन्धः यः गरीयान् सम्बन्धः परमपुरुषेण सह एतेषामपि त्रयाणां चेतः युक्तं वर्तते परन्तु उद्देशः अन्यः युक्तचेतसत्वं युक्तचेतस्त्वं तेषु अस्ति अत एव तेऽपि मां विदुः कदा प्रयाणकाले ते अन्तकाले एतत् शरीरवियोगकाले मां जानन्ति माम् अवगच्छन्ति मम उपासनं कुर्वन्ति यदवाप्तव्यं लौकिकं तत्सर्वमपि अवाप्य पूर्णाः सन्तुष्टाः आनन्दिताः अन्ततो गत्वा त्रस्ताः अपि अतः ते
मयि युक्त चेतसत्वं तेषु वर्तते इति कृत्वा ते मां विदुः इति तु उपपादितमासीत्। अतः इदानीं तदाधारेणैव अयं अर्जुनः श्रीकृष्णं पृच्छति तत्रैव अधिभूतम् अधियज्ञम् अधिदैवम् इत्यादिरूपेण भवता निरूपितं खलु तत्किम्। तम् अधिकृत्य वर्तते इति चेत् तत्सर्वमपि परमपुरुषाधीनमेव, तर्हि तत् परमपुरुषः इत्येवं रूपेण उच्यमानं तत् ब्रह्म तत् किम्? अतः पृच्छति। पूर्वं प्रोक्तं खलु तदध्यात्मं किं ब्रह्म किम्, येन च कर्मणा एषः तमवाप्नोति अविद्यातः प्रारब्धकर्मभ्यः पूर्णरूपेण विलुप्तो भवति मृत्युना तरितो भवति, तत्तादृशं तत् कर्म किम्? हे पुरुषोत्तम श्रीकृष्णनारायण, त्वमेव मत्कृते समुत्पन्नम् इदं सन्देहादिकम् परिजिहीर्ष अथवा परिहरस्व, परिहारं करोतु। ब्रह्म किम्, अध्यात्मं किम्, अधिभूतं किम्, अधिदैवं किम्, किं किं प्रोक्तम्? अधिदैवमिति किं प्रोक्तम्? अधिभूतमिति अनेन सह कोऽयमधियज्ञः? अधियज्ञः इत्याकारकः कीदृशः भवति? सः अधियज्ञः परमपुरुषमधिकृत्य क्रियमाणः अयं यज्ञः आराधनं तत् कथं कुत्र? अत्र देहे, अत्र देहे अधियज्ञः कः इति तमेव पुरुषोत्तमं नारायणं मधुसूदन इति सम्बोध्य पृच्छति। अस्मिन् देहे एषः कः? किञ्च प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः? एते यद्यपि युक्तचेततः इत्युक्तमासीत्, आर्तः जिज्ञासुः अर्थार्थी एतेऽपि परमपुरुषे एव स्वीयं चित्तं समुपस्थापयन्ति, परन्तु धनाद्यर्थं नष्टैश्वर्यं विद्यमानस्यैव ऐश्वर्यस्य परिरक्षणं, परन्तु उद्देशः ऐश्वर्यस्य, उद्देशः ऐश्वर्यं, तदर्थमपि परमपुरुषे युक्ताः, अतः इमे युक्तचेतसः, इमे आत्मानः नियतरूपेण परमपुरुषे एव मग्नाः तच्चिन्तनरताः, अतः नियतात्मभिः एभिः
प्रयाण प्रयाण काले अयम कथम ज्ञेयो भवति परमात्मा। तो ही क्रियमाणं तो निखिलं कर्म श्रौतं कर्म सर्वत्रापि परमपुरुषस्यैव अनुसंधानं भवति। परंतु अत्र येते आराधनादिकम् ऐश्वर्याद्यर्थं कुर्वन्ति, परंतु आराधनं परमपुरुषस्यैव कुर्वन्ति, परमपुरुषे एव लीना भवन्ति। अतः इमे नियतात्मानः तादृशैः नियतात्मभिः येभिः आर्तादिभिः अयम् परमात्मा परम ब्रह्म कृष्णनारायणः कृष्णनारायण रूपेण विद्यमानः त्वम् इत्यर्थः। कथं ज्ञेयोसि इति पृच्छति अर्जुनः। तत्र भाष्यम् जरामरणमोक्षाय भगवन्तमाश्रित्य यतमानानां ज्ञातव्यतया उक्तं तद्ब्रह्म अध्यात्मं च कर्म च किम् इति वक्तव्यम् ऐश्वर्यार्थिनां ज्ञातव्यम् अधिभूतम् अधिदैवं च किम् त्रयाणां ज्ञातव्यः अधियज्ञशब्दनिर्दिष्टश्च कः तस्य च अधियज्ञभावः कथम् प्रयाणकाले च येभिः त्रिभिः नियतात्मिभिः कथं ज्ञेयः असि। आर्तादयः इमेऽपि परमपुरुषमेव आश्रित्य वर्तन्ते, परंतु दुखादि निवृत्त्यर्थम् अंततो गत्वा जरामरण मोक्षाय अपि एतस्यैव आश्रयणं कर्तव्यम्। जरामरण मोक्षाय एतस्य परमपुरुषस्य आश्रयणं करोति, यस्य आश्रयणं करोति तदेव ब्रह्म। तादृशम् इदं कर्म ब्रह्म किम् इति प्रश्नः। यतो हि मोक्षार्थं सर्वे प्रयतन्ते, नाम दुःखनिवृत्त्यर्थं सर्वेषां प्रवृत्तिर्भवति। दुःखं मे मनागपि मा भूत् सुखमेव सर्वदा भवेत् इति धिया सर्वेऽपि प्रवृत्ताः भवन्ति। बहवः भगवन्तम् आश्रित्य यतमानाः भवन्ति। ज्ञातव्यतया उक्तं तत् परं ब्रह्म तत् किमिति वक्तव्यम् इत्यर्थः। ऐश्वर्यार्थिनां त्रयाणाम् अधिभूतम् अधिदैवं च किम्। ऐश्वर्यार्थिनः परमपुरुषस्य आश्रयणं कुरु।